ओम परस्परदेवानां साक्षात् ओम सीतारामचंद्र परब्रह्मणे नमो नमः। नानाविधं परिमलपत्र पुष्पा समर्पयामि, धूपमाघ्रापयामि। ॐ वनस्पतिर्वेत्ते नानागन्धेषु आग्नेयसर्वदेवानां धूपोऽयं धूपमाघ्रापयामि। साक्षात् प्रत्यक्षं दर्शयामि, धूपदीपानन्तरं समर्पयामि। नैवेद्यं ददामि। ॐ भूर्भुवस्वः आनन्दकर्पूरमङ्गलनीराजनं रक्षान्धारयामि करोमि। श्रीमत्कमालगोविन्दो हरि महादेवे जग्ने विष्णुपत्यजने तन्नो लक्ष्मीयोग्यादौ श्रीमहाशिवराजनः अन्तपुष्पान् समर्पयामि, आत्मविष्णुयामि, पुनः पूजां कुर्यामि, सर्वपूजामि, यत्र पूजायामो सर्वपूजायामि न्यूनं सम्पूर्णव्याधि सत्यवर्धनं मन्त्रहीनं क्रियाहीनं भक्तेन परमेश्वरीं यत्पुष्पात्मयामि एतत्पुनः परमेश्वर्यात्मस्वरूपं अश्रुमानस्यां महालक्ष्मी देवता स्वरूपं सत्यार्थं विद्यमानस्य कामान् हरिः ओम्। ओम नारायण स्वामी माधवाय स्वाम ओम सूर्यनारायण महाकृष्णाय ओम वामनाय ओम श्रीधराय ओम ऋषिकेशनारायण ओम दामोदराय ओम शंकर वासुदेव कृष्णाय ओम हरये नमः कृष्ण नमः। अतिस्वान् भगवान ओम नमो भगवते। ओम नमस्ते रुद्रं नमस्ते दुर्नेवाभ्यां देवहं राधे विश्वकमाशं बहो देवं शिवाय हत्यां राधे प्रतिपादनं प्रियानस्तं वायुं रामं देवं तत्र शिवां यत्प्रदां कुर्मां शिवे वर्गात् यथां दुरतिम् अद्य उद्योगब्राह्मणे जौखिरोम् अहे सुभगान् बुद्धैर्वान् असो ध्रुवान् एते मातुत्राबुद्धविश्वविदावेन असो त्रिदेव भविदान् उतैनां कृताज्ञान् उतैनां विश्वाभोगभोक्तवहं नमो त्रिदेवाय सहस्राक्षाय विद्येन् असो वेदस्वामन्त्रेभ्यो नमः नमो प्रियोरामि यत्प्रायोगान् अदस्राक्षे नमस्ते नमस्ते सुरगुणिष्ठे पराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय विकाराय कालात्माय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय शिवं महादेवाय नमः। नमो हिरण्यपादेनां नमो नमो रामदेय नमो नमः सत्यजलाय नामदेय नमो नमो वृक्षाय गाजने नामदेय नामदेय नमो नमः भवद्भेदे नामदेय नमो नमः रोहिताय नमो नमो मन्त्रनामदेय नमो नमो भगवते दोषाय नमो नमः नमः धर्माय वेदनामदेय नमो नमः नामदेय नमो नमः पञ्चदेवन्ते वायुनामदेय नमो नमः विद्यानामदेय नमः गाजने नमो नमः गणे नमो नमः विरोधे नमो नमः नमो नमः नमो नमः नमो भवाय नमो नमो अरोमं हराहरामं सोमाय नमो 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 येषां पुरुषाणामेषां ऋतूनां मारोमो येषां समुदं ईश्वरे सर्वभूतानां श्रीगन्धान् धारयामि। चन्द्रस्योपकल्पनार्थे समर्पयामि। अथ पुष्पा समर्पयामि। तव पूजां करिष्यामि। एकविस्मैवार्पणं काशे क्षेत्रनिवासिन्द्रागणं दया प्रियाविस्मैवार्पणं उमया स देवेन वाहनं निश्चयकरम् इतरेरोवाकेश्वरविस्मैवार्पणम् एकञ्च वृत्तेक्षा कोटीश्वरलभेदं महादेवेश पूजार्थम् एकविस्मैवार्पणम् श्री भगवान् देवताभ्यो नमः। ओम शिवाय नमः। ओम महेश्वराय नमः। ओम शंभुवे नमः। ओम विनायकाय नमः। ओम केतराय नमः। ओम वामदेवाय नमः। ओम विरूपाक्षाय नमः। ओम भगवते नमः। ओम निर्लोहिताय नमः। ओम शंकराय नमः। ओम पुरपाणे नमः। ओम खट्वाङ्गिने नमः। ओम विष्णुवल्लभाय नमः। ओम श्रीकृष्णाय नमः। ओम श्रीकानाथाय नमः। ओम श्रीकण्ठाय नमः। ओम भक्तवत्सलाय नमः। ओम भवाय नमः। ओम शर्वाय नमः। ओम पशुपते नमः। ओम रुद्राय नमः। ओम भूतपते नमः। ओम सानवे नमः। ओम मणिपुत्याय नमः। ओम दिगंबराय नमः। ओम अष्टमूर्तये नमः। ओम अनेकात्मने नमः। ओम सात्विकाय नमः। ओम शुद्धविग्रहाय नमः। ओम शाश्वताय नमः। ओम खण्डपशवे नमः। ओम अजाय नमः। ओम पाशविमोचनाय नमः। ओम रुद्राय नमः। ओम पशुपते नमः। ओम दीपाय नमः। ओम महादेवाय नमः। ओम अभ्याय नमः। ओम हरे नमः। ओम पूजनये नमः। ओम अभ्यर्थाय नमः। ओम दक्षात्वरहराय नमः। ओम हराय नमः। ओम भगनेत्रे नमः। ओम अभ्यर्थाय नमः। ओम सहस्राक्षाय नमः। ओम सहस्रते नमः। ओम वर्धनाय नमः। ओम अनन्ताय नमः। ओम तारकाय नमः। ओम परमेश्वराय नमः। ओम परब्रह्मणे नमः। श्री भवानी देवताभ्यामि धूपमां ग्रापयामि। वनस्पतिवेदिके नानागन्धैर्परितं आस्ते देवानां होमाग्रापयामि। साक्षात् दीपं धूपदीपस्यामि नैवेद्यं ददाति। ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गं देवयातुं अमृतं देवताभ्यामि धनचक्रां निवेदयामि। ओम नैस्वाहां यस्वाहां यस्यामि अस्तोत्यामि मुखस्यामि साम्यामि अथ नीराजनं ददाति। ओम नीराजनं।